आदित्यहृदयम् आदित्यः सविता सूर्यः खगः पूषा गभस्त्रिमान् सुवर्णस्वदृशो भानुस्वर्णरेता दिवाकरः हरिदस्वहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोर्मदनः शम्भुस्पष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमोभेदीरुग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीतिप्लवङ्गमः आतपि मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महतेजो रत्नः सर्वभवोद्भुवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशुरादित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वरक्षाय ज्योतिषां नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोरभिघ्नाय रवये लोकसाक्षिणे आदित्यहृदयं सम्पूर्णम्।